राम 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 राम। Srimad Valmiki Ramayana Sundarakanda Parayanam, 42nd Sargam. Here Hanuman is destroying all the Rakshasas gang. All are requested to pray for yourself and universe and observe these slokams very devotionally. द्विचत्वारिंशः सर्गः। राक्षसकिङ्कराणां वधः। ददह पक्षिनिनादेन वृक्षभङ्गस्वदेन च बभूवुस्त्रासः सम्भ्रान्ताः सर्वे लङ्कानिवासिनः। विद्रुताश्च भयत्रस्ताः विनेतुर्मृगभक्षिणः राक्षसां च निमित्तानि क्रूराणि प्रतिबेधिरे। ततो गदायां निद्रायां राक्षस्यो विकृतानना तद्वनं ततृषुर्भग्नं तं च वीरं महाकपिं स तान्दृष्ट्वा महाबाहुर्महासत्त्वो महाबलः चकार सुमहोद्रोभं राक्षसीनां भयावहम्। ततस्तं गिरिसङ्काशमतिकायं महाबलं राक्षस्यो वानरं दृष्ट्वा पप्रच्छुर्जनकात्मजा। को अयं कश्च कुतो वा अयं किं निमित्तमिवागतः कथं त्वया सहानेन संवादः कृत इत्युत। आक्ष्वानो विशालाक्षि मा भूत् सुभगे भयं संवादमसितापाङ्गे त्वया किं कृतवानयम्। अथाब्रवीत्तदा साध्वी सीता सर्वाङ्गसुन्दरी रक्षसां भीमरूपाणां विज्ञाने मम का गतिः। यूयमेवाभिजानीत यो अयं यद्वा करिष्यति अहिरेव ह्यहे भ्रातान् व्यजानाति न संशयः। अहमप्यक्षभीतास्मि स्ननं जानामि गोऽन्वयं वेद्मि राक्षसमेवैनं कामरूपिणमागतम्। वैदेह्या वचनं श्रुत्वा राक्षस्यो विद्रुता दृढं स्थिताः काचित् गताः काचित् रावणाय निवेदितुं। रावणस्य समीपे तु राक्षस्यो विकृताननाः विरूपं वानरं भीममाज्ञादुपगच्छक्रमुः। अशोकवनिकामध्ये राजन् भीमबलप्रभुः कपिः सीतया कृतसंवादस्तिष्ठोदितमितविक्रमः। न च तं जानकी सीता हरिं हरिणलोचनाः अस्माभिर्बहुधा पृष्टा निवेदयितुमिच्छति। वासवस्य भवेद्दूतो दूतो वैश्रवणस्य वा प्रेक्षितो वा अभिरामेण सीतान्वेषणकाङ्क्षया। तेनाद्भुतरूपेण यत्तत्तव मनोहरं नानामृगगणाकीर्णं भ्रंकृष्टं प्रमदावनं न तत्र कश्चिद्दृश्यो यस्तेन च विनाशितः। यत्र सा जानकी सीता स तेन न विनाशितः। जानकी रक्षणार्थं वाश्रमाद्वा नोपलक्ष्यते अथवा गः श्रमदस्तस्य सैव तेना प्रशिता। चारुपल्लवपुष्पाढ्यं यं सीता स्वयमास्थिताः प्रवृद्धशिंशुपालरुषः स च तेनोऽभिरक्षितः। दस्यो कुरूपस्याग्रं त्वं दण्डमाझातुमर्हसि सीता सम्भाषिता येन तद्वनं च विनाशितम्। मनः परिगृहीणां तां तव रक्षोगणेश्वरः। गः सीतामभिभाषेण यो न स्यात् न्यग्धजीवितः। राक्षसीनां वचः श्रुत्वा रावणो राक्षसेश्वरः सुधाग्निरिव ज्वालः गोपसंवर्धितेक्षणः। दश्यकृद्दश्यनेत्राभ्यां प्रापदन्न सुरुन्दवः दीप्ताम्यव दीपाभ्यां हासिषस्नेहबिन्दनः। आत्मनः शत्रुसान् शूरान् किङ्करान् नम राक्षसान् व्याधिदेशमहातेजा निग्रहार्धं हनुमत। देशामचिदिहाश्रं किङ्कराणां दरश्विनां निर्ययुर्भवन्नास्मान् कूडमुद्गरपाणयः। महोदरा महादंष्ट्रा घोररूपा महाबलाः युद्धाभिमानसा सर्वे हनुमद्ग्रहणोन्मुखाः। देकबिन्दं समासाद्य धोरणस्थमवस्थितम् अभिभेदुर्महावेगा पतङ्गा इव भावगम्। देकदाभिर्विचित्राभिः परिगैः काञ्चनाङ्कदैः आजघ्नुर्वानरश्रेष्ठं सरैश्चादित्यसन्निभैः। मुद्गरैः पट्टिशैः चूलैः प्रासधूमरशक्तिभिः परिवार्य हनुमन्तं सहसा दश्रुतकृतः। हनुमानवितेजस्वी श्रीमान् पर्वतसन्निभः सीतावाविन्द्यवाकूलं ननादच्च महास्वनं। स भूद्वा सुमहोघायो हनुमान् मारुदात्मजः तृष्टमास्फोटयामास लङ्कां शब्देन पूरयन्। दश्यास्फोटिता शब्देन महता सानुनाथिनाः भेदुर्विहङ्का गगनादुच्चैसेदम घोषयत्। जयद्यदि भवो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिभावितः। दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् च दृशन्यानं निगन्धरमरुदात्मजः निगन्धर मारुदात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलापिस्तो प्रहरदः पादपैच्च सहस्रश। अर्दयित्वा पुरीं लङ्कामभिलाध्य च मैथिली संवृतोऽर्धो गमिष्यामि भिक्षतां सर्वक्षरां। दश्यसन्नादप्रदेण दे अभलन् भयशङ्किताः तत्रुदृश्च हनुमन्दं सन्ध्यामेघमिबन्धदम्। स्वामि सन्देशनिसङ्गास्ततस्ते राक्षसा कविं चित्रैः प्रहरणैर्भीमैरभिपेदु ततस्ततः। शतैः परिवृतः शूरैः सर्वदः स महाबलः आशसातयसं भीमं परिगं धोरणाश्रितं सतं परिघमाधाय जकान च निचाचरन्। शब्बन्धकमिवदाय स्फुरन्तं विनतासुदः विच्चारम्भरे वीरः परिगृह्य च मारुतिः। सहध्वा राक्षसान् वीरान् किङ्करान् मारुदात्मजः युद्धकाङ्क्षी पुनर्वीर स्तोरणं समुभाषित। ततस्तस्माद् भयान्मुक्ता गदिष्यद्दरराक्षसाः निगदान् किङ्करान् सर्वान् रावणाय न्यवेदयन्। स राक्षसानां निहतं महद्बलं निशंच राजा परिवृद्धलोचन समाधिदेशा प्रतिमं पराक्रमे प्रहस्तपुत्रं समरे सुधूर्जयम्। इति श्रीमद् रामायणे सुन्दरकाण्डे द्विचत्वारिंशः। सर्गः। Thus, in this Srimad Valmiki Ramayanam, Sundarakanda Parayanam, 42nd Sargam, Hanuman destroying all the Rakshasas. Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram. Jai Bol Anjaneya Swami ki Jai.